श्रीगुरुभ्यो नमः। हरिः ओम्। श्री आदिशंकरர் अरुளிய श्री कामाक्षी सूत्रम। कल्पानोकपुष्पजालविलसन् नीलालकां मातृकां कान्तां कञ्चतलेक्षणां कलिमल प्रध्वंसिनीं कालिकां काञ्चीनूपुरहारधामसुभगां काञ्चीपुरीनायिकां कामाक्षीं करिकुम्भसन्निभगुचां वन्दे महेशप्रियां। काशाभां शुगभाशुरां प्रविलसत् कोशातही सन्निभां चन्द्रार्कानललोचनां सुरुचिरा लङ्कारभूषोज्ज्वलां ब्रह्मश्रीपदिवासवादिमुनिभिः संसेवितां कृत्वयां कामाक्षीं गजराजमन्दगमनां वन्दे महेशप्रियाम्। ऐं क्लीं शौरिधियां वदन्ति मुनयः तत्त्वार्थरूपां परां वाचां मादिमकारणं हृदि सदा ध्यायन्ति यां योगिनः। बालां पालविलोचनां नवजपा वर्णां सुषुम्नाश्रितां कामाक्षीं कलितावदं ससुभगां वन्दे महेशप्रियां। यत्पादाम्बुजरेणुलेशमनिशं लब्ध्वा विदत्ते विधिः विश्वं तत्परिपादि विष्णुरखिलं यस्य प्रसादाच्चिरं रुद्रसंहरदीक्षणात् तदखिलं यन्मायया मोहितः कामाक्षीमधिचित्रचारुचरितां वन्दे महेशप्रियां। सूक्ष्मधरां सुलक्षिततनुं शान्ताक्षरैर्लक्षितां वीक्षाक्षिक्षितराक्षसां त्रिभुवन क्षेमङ्गरीम् अक्षयां साक्षाल्लक्षणलक्षिताक्षिरमयीं दाक्षायणीं साक्षिणीं कामाक्षीं शुभलक्षणैः सुललितां वन्दे महेशप्रियाम्। ओङ्काराङ्गनदीपिकाम् उपनिषत् प्रसादपारावतीं आम्नायाम्बुधिचन्द्रिकाम् अदतमव प्रध्वंसहंसप्रभां काञ्चीपट्टणपञ्जरान्तरशुगीं कारुण्यकल्लोलिनीं कामाक्षीं शिवकामराजमहिषीं वन्दे महेशप्रियाम्। श्रृङ्गारात्मकवर्णमात्रपठनात् ऐं क्लीं श्रियं तन्वतीं चिन्मात्रां भुवनेश्वरीमनुदिनं भिक्षाप्रदानक्षमां विश्वागौघनिवारिणीं विमलिनीं विश्वम्भरां मातृकां कामाक्षीं परिपूर्णचन्द्रवदनां वन्दे महेशप्रियां। वाग्देवीति च यां वदन्ति मुनयः क्षीराब्धिकन्येति च शोणीबृन्दनयेति च श्रुतिगिरः यामामनन्ति स्फुटम् एकानेकबलप्रदां बहुविधाकारास् धनुस्तन्वतीं कामाक्षीं सकलार्तिपञ्चनपरां वन्दे महेशप्रियां। मायामादिङ्गारणं त्रिजगताम् आराधितां कृत्वयाम् आनन्दामृतवारिराशिनिलयां विद्यां विपश्चित्यां मायामानुषरूपिणीम् अनिलसन्मध्यां महामातृकां कामाक्षीं करिराजमन्दगमनां वन्दे महेशप्रियां। कान्ताकामधुगाकरीन्द्रगमना कामारि वामाङ्गः कल्याणी कलितावतारसुभगा कस्तूरिका सर्चिता कंबाधीररसालमूलनिलया कारुण्यकल्लोलिनी
कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता। इति श्रीमदादिशङ्कराचार्य विरचितं श्रीकामाक्षि स्तोत्रं सम्पूर्णम्।